ह्रीं श्रीं क्लीं सौः महालक्ष्मी नमः स्वाहा ह्रीं श्रीं क्लीं सौः महालक्ष्मी नमः स्वाहा ह्रीं श्रीं क्लीं सौः कमले कमलालये प्रसीद प्रसीद ह्रीं श्रीं क्लीं सौः महालक्ष्मी नमः स्वाहा ह्रीं श्रीं क्लीं सौः कमले कमलालये प्रसीद प्रसीद ह्रीं श्रीं क्लीं सौः महालक्ष्मी नमः स्वाहा ह्रीं श्रीं क्लीं सौः कमले कमलालये प्रसीद प्रसीद ह्रीं श्रीं क्लीं सौः महालक्ष्मी नमः स्वाहा ह्रीं श्रीं क्लीं सौः कमले कमलालये प्रसीद प्रसीद ह्रीं श्रीं क्लीं सौः महालक्ष्मी नमः ओम श्री ओम नमः परमलक्ष्मी विष्णुवक्षस्थिताये रमाये आश्रिततारकाये नमो वन्यदेव्याय नमः ओम श्री ओम नमः